Hari Om. Hari Om. Wishing you a very, very auspicious Janmashtami. So we will start from Parthaya. Today we will chant only Gita. So today as we learn and then we will try to chant something more because of today's thing. Let's start from Gita Dhyanam from Parthaya Prati Bodhitam. So first we will start our class. Om Sahana Vavatu Sahano Bhunaktu Sahaviryam Karvavahai Yejasvinavadit Tamastu Ma Vidvishavahai Om Shanti Shanti Harihi Om Om Satchidananda Rupaya Vishvotpatyadi Hetave Tapatraya Vinashaya Sri Krishnaya Vayam Namaha Om Sri Guru Paramparaya Namaha Om Sri Guru Bhyo Namaha Samastajana Kalyane Niratam Karunamayam Namami Chinmayam Devam Sadgurum Brahmavidvaram. So we will start from Parthaya Pratibodhitam. Today we will chant only Bhagavad Gita. Om Parthaya Pratibodhita Bhagavata Narayanena Swayam Vyasena Krathita Purana Munina Madhye Mahabharatam Advaitaamritavarshiniim Bhagavatim Ashtadashaadhyayinim Amba Tvamanusandathami Bhagavad Gite Bhavadveshinim Namostu te Vyasa Vishala Buddhe Phularavindaayatapatra Yena tvaya bharatatailapurnaha Prajvalita jnanamayah pradeepaha Prapanna parijataya Totra vetraikapanaya Jnanamudraya Krishnaya Gītāmritaduhe namaha Sarvopaniषदो गावः दुग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत् वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्. I'm sorry. भीष्मद्रोणतटा गान्धारनीलोपला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी
सोत्तीर्णा खलु पाण्डवैरणनदिः कैवर्तकः केशवः पाराशर्यवचः सरोजममलम् गीतार्थगन्धोत्कटम् नानाख्यानककेसरम् हरिकथा सम्बोधनाबोधितम् लोके सज्जन षट्पदैरहरहः पेपीयमानं मुदा भूयाद् भारत पंकजं कलिमल प्रध्वंसिनः श्रेयसे मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गवदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुःसुरासुरगणाः देवाय तस्मै नमः देवाय तस्मै नमः। ओम श्री परमात्मने नमः। अथ प्रथमोऽध्यायः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत संजय। संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यं महतिं च मुं व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तान् निबोध द्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामविकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य संजनयन् हर्षं पुरुवृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दध्मौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च
पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दध्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सह देवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दध्मुः पृथक् पृथक् सघोषोधार्तराष्ट्राणां हृदयानि व्यधारयन् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युत यावदेतान्निरीक्ष्येऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं ययेतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः संजय उवाच एवमुक्तो ऋषिकेशः गूढाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्रापश्यत् स्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः विषीदन्नमिदं ब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द
किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नः राज्यं भोगाः सुखानि च तैमेव स्थिता युद्धे प्राणान् त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुरः पौत्राः श्यालाः सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि ज्ञतोऽपि मधुसूदन अपि अपि त्रैलोक्यराज्यस्य हेतुः किं नु महि कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्याज्जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत. I think till 40 we learn. Am I right? So from 41 today we will learn. अधर्माभिभवात् कृष्ण अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसंकरः जायते वर्णसंकरः. So no, we have learned till 45. Till 45. So till 45 we will chant together. अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसंकरः संकरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः दोषैरेतः कुलघ्नानां वर्णसंकरकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नः कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवतीत्यनुशुश्रुमा अहो बत महत् पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताम्. Up to that we learned. So we will learn from 46th sloka.
यदि माम प्रतीकाशम प्रतीकारम sorry यदि माम प्रतीकारम अशस्त्रम अशस्त्रम शस्त्रपाणयः यदि माम प्रतीकारम अशस्त्रम शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् तन्मे क्षेमतरं भवेत्. So together, यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत्. संजय उवाच संजय उवाच एवमुक्त्वा actually evamuktva Arjuna, so it will be technically chanted evamuktva Arjuna sankhye evamuktva Arjuna sankhye rathopastha upavishat or upavishat. Some places it is there upavishat. Rathopastha upavishat visrijya sasharam chapam shoka samvigna manasaha shoka samvigna manasaha. Sanjaya uvacha evamuktva Arjuna sankhye rathopastha upavishat visrajya sasharam chapam shoka samvigna manasaha shoka samvigna manasaha. Here the first chapter is ended. So when it is chanted, the one information I will give you, it will be nice for you. So that Gita, firstly divided, not divided, it was completely 700 sloka. Madhusudan Saraswati ji divided into that, and after that he named all the chapter. Like this is Arjuna Vishad Yoga. Vyasadeva has not written that. Madhusudan Saraswati ji has named all the chapters. Okay. But it is accepted by all wise people, Panditas. That is why in all the books you will find this ending portion, Om Tat Sat. Please chant with me. And a lot of people chant in different manner, but this is the style we, Chinmay Mission, then Ramakrishna Mission, then Kailas Math,
We chant in that manner. Om Tat Sat space Iti Srimad Bhagavad Gita Su Iti Srimad Bhagavad Gita Su small U Upanishatsu তাহলে ওম তৎসৎ ইতি শ্রীমদ্ ভগবদ গীতাসু উপনিষৎসু space then brahma vidyayam space yoga shastre Shri Krishnarjuna Samvade Arjuna Vishada Yogo Namaha Prathamodhyayaha chant together. Om Tat Sat Iti Srimad Bhagavad Gitasu Upanishatsu Brahma Vidyayam Yoga Shastre Shri Krishnarjuna Samvade Arjuna Vishada Yogo Nama Prathamodhyayaha. Today, because of everyone's personal Janmashtami puja and all those, participants are very less. So this is a good opportunity for us. May we listen from everyone else the chanting this 47 sloka. One by one I will ask to chant. So 1, 2, 3, 4, 5. 9 sloka everyone will chant. Is it possible? First Jetli ji. Hanji. From first sloka. Dharma kshetra kurukshetra. Sri Paramatmane Namaha. Om Sri Paramatmane. Sri Paramatmane Namaha. See, please. In Hindi it is Paramatmane. In Sanskrit it is clearly Paramatmane, not Paramatmane. Pa and Ra will be pronounced clearly and it is the full letter. Paramatmane. Okay. Sri Paramatmane Namah. Dhritarashtra Upacha. Dharma Kshetre Kurukshetre. Samaveta Yuyutsavah. Mamakaha Pandavaschaiva. No. Mamakaf. Because Pa is there, Upadmanya. You didn't note it. Yes. Mamakaha Pandavaschaiva. Kim Kurvat Sanjaya. No. Sanjay. Kima kurvata kim nahi. हलंत नहीं है जेटली जी. कीमा कुर्वता किम. जल्दी बोलना. नो जल्दी होने से ये अकुर्वत कृ धातु. अकुर्वत is one meaning. Kurvata is different meaning. So if you skip it, then the meaning will be changed. Kima kurvata, not kim kurvata. Okay. Tell. Kima kurvat Sanjaya.
संजय उवाच दृष्ट्वा तु पाण्डवानीकम् व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् राजा वचनम् अब्रवीत्. राजा वचनं ब्रवीत् Vachanam Avravit. Please note it. Raja Vachanam Avravit or Raja Vachanam Abravit. Yes. राजा वचनम् अब्रवीत् Good. पश्येतां पाण्डुपुत्राणाम् आचार्य महतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासाः Good. भीमा Good. अत्र शूरा महेश्वासाः भीमार्जुन. Sasha. Hey, when I told good, you only No, committed. I said that wrong. No, Okay, sir. good. अत्र शूरा महेश्वासाः Swasaha. Visarga will come. अत्र शूरा महेश्वासाः भीमार्जुन समायुधि. Not Bhimarjun. Bhimarjuna. Na is a complete word. It is not Hindi. Bhimarjuna Samayudhe. भीमार्जुन समायुधि. Good. युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः तानः सैव्यश्च नरपुङ्गवः युधामन्युश्च. No. Dhrishtaketuschekitanaः काशीराजस्य वीर्यवान्. दृष्टकेतुश्चेकितानः काशीराज. Visarga's pronunciation will be like Hakara. Hakara. You forgot. If Visarga is splitted over there, Hakara, and Hakara's pronunciation will be according to the preceding vowel. Dhrishtaketuschekitanaha. यही तो बोला था. नहीं आप बोला. दृष्टकेतुश्चेकितानः. हाँ yes. दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान्. ठीक है. एकदम. पुरजित कुंती भोजश्च सैव्यश्च नरपुङ्गवः. Good. युधामन्युश्च विक्रान्तः उत्तमोजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः. Wonderful. अस्माकं तु विशिष्टाये तान्निबोध द्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते. Wonderful. भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः. कृपश्च समितिञ्जयः अश्वत्थामा. जयः समितिञ्जयः. yes. अश्वत्थामा विकर्णश्च
सोमदत्तिस्तथैव च सोमदत्तिस्तथैव च Yes. अन्ये च बहवः सुराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः Wonderful. अपर्याप्तम् Bas, Jetli ji. Jetli ji. Next turn. Jayasri Khetawat Amma. हरि ओम। Yes. अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं No, त्विदमे Amma. Paryaptam. Paryaptam. पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम्। Oh, can you chant the first word? First word of 10th sloka again. अपर्याप्तं Yes, clear. 11. अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि Good. तस्य सञ्जन्यनर्षम् No. Sanja Sanjan Harsham. Harsham. Tasya Sanjanyanya Harsham. No. Amma. Sanjanayan. Sanja. First Sanja. Nayan. Harsham. Tasya Sanjanayan Harsham. Wonderful. Please. Guru It is not Amma. Make it, break it into 3, not Sanjan. It is completely Sanja. Sanja. Then Nayan. Then Tasya Harsham. Sanja Nayan Harsham. Yes. Tasya Sanjanayan Harsham Guru Vriddha Pitamaha Sinhanadam Vinod Singhanadam Vinodyochehi Sangadadmo Pratapavan Shankham Dadmo Pratapavan. Yes. Tatah Sankhascha Dheya Tatash. Amma Tatash. Yeah, okay. Tatash Sankhascha Dheryascha Panamanaka Gomukhaha Sahasaivaabhyahanyanta Sashabdastumulo Bhavat. Good. Tatasveteryukte Mahati sandane sthitau Madhava Pandavaschaiva Divyo Shankho Pradhatmatuhu Panchajanyam Rishikeshaha Devadattam Dhananjayaha Pondram Dadmau Mahashankham Bhimakarma Vrikodaraha. Good. Ananta Vijayam Raja Kunti Putro Yudhishthiraha Nakula. Amma. Is Dirgha Kunti. Oh yeah. Ananta Vijayam Raja
कुन्ती पुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ Shughashamani, Shughasha, you are telling it is Oh. wrong. Sughoshamani, Sughoshamani. सुघोषमणिपुष्पकौ Wonderful. काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकीश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् ददमुः पृथक् पृथक् Shankhan, Dadmuf, Prithak, Prithak, please tell. शङ्खान् ददमुः No, no, पृथक् Amma. Dadhamu nahi, Dadmu. Dadmu. ओके शङ्खान् दद्मुः पृथक् पृथक् Wonderful. Next is Sangeeta Amma. Yes. Hari Om, Hari Om. Yes, I can't see you. I want to see you. Yes. Hari Om, Hari Om. सघोषोधार्तराष्ट्राणां हृदयानि वधारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् Hari Om. Your chanting is wonderful, but something what we are learning over here, like Saghosho O Dhartarashtraanam Hridayani Vyadarayat. Then Navascha Prithivim Chaiva Tumu Tumulo Vyanunadayan. Again, एक बार फिर से बोलो. Of course. सघोषोधार्तराष्ट्राणां हृदयानि वधारयत्. Why are you telling Hridayani? It is Hridayani. Hridayani. हृदयानि वधारयत् नभश्च पृथिवीं चैव Prithivim. नभश्च पृथिवी चैव तुमुलो व्यनुनादयन् Wonderful. अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यं पाण्डवः धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतानिरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं य एतेऽत्र समागताः. No. Yayetetra. य एतेऽत्र समागताः Gataha.
समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः संजय उवाच एवमुक्तो ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोण प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतान् समवेतान् कुरूनिति up to that because oh no Ramakrishna ji has come na. Okay chant तत्रापस्य स्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् भ्रातॄन् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् सखीं तथा शशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष स कौन्तेयः सर्वान् wonderful amma wonderful next Soumya amma my guru ma she is wonderful. Soumya amma Hari Om. yes we all want to be blessed by seeing your holy face. Hari Om. Soumya Hari Om. Hari Yes. Tasma No. Amma. from 20. 28 from 28. Arjuna Uvacha. No. Kripaya paraya vishta. That Sanjay Uvacha is going on. Kripaya paraya vishtaha vishidanidamabravit. Arjuna Uvacha Drishtvemam swajanam Krishna Yuyutsum samupastitam Sidanti mama gatrani Mukam cha parishusyati Vepatuscha sharire me Romaharshascha jayate Gandivam samstate hastat Tvakchaiva paridahyate Nacha shaknomyavastatum Brahmativa cha me manaha Nimittani cha pashyami Viparitani keshava Nacha shreyo nupashyami Hatva swajanamahave Na kangshe vijayam Krishna Na cha rajyam sukhani cha Kim no rajyena govinda Kim bhogair jivitena va Yeshamarte kangshitam naha Rajyam bhoga sukani cha ta imeva stita yuddhe pranam styaktva dhanani cha acharya pitarah putraha tataiva cha pitamahaha matulah shvashurah putraha Tathaiva cha pitamahaha Tataiva cha pitamahaha
मातुलाः श्वशुराः पौत्राः शालाः सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नु मही कृते हेतोः हेतोः किं नु मही कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यार्जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः Wonderful. Ushamma. Ushamma. Please unmute yourself first. Ushamma. तस्मानाः वदं हन्तु धार्तराष्ट्रान् सबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रदोहे च पातकम् ज्ञेयमस्माभिः पापादस्मानि वर्तितुं कुलक्षयकृतं दोषं प्रश्यवती जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कुस्र अधर्मोऽभिभवत् अच्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दृष्टासु वार्षेण Amma. हाँ, स्त्रीषु स्त्रीषु दृष्टासु वार्षणेय जायते Amma. Dushtashu. Dushtasu. दुष्टासु वार्षणेय जायते वर्णसंकरः संकरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो रैष्यां लुप्तपिण्डो Amma. हाँ, Yesham. येषां लुप्तपिण्डोदक्रियाः दोषैरैतै कुलघ्नानां वर्णासङ्कराकेः Varnasankara karakaihi. कैः No, Varnasankara karakaihi. Please. वर्णसङ्करकारकैः उत्सादन्ते जातिधर्माः Utsadyante. उत्साद्यन्ते धातिधर्माः No, Amma. Utsadyante. उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो वासः अच्छा No, Soho, Amma. Okar actually, because of Sandhi rule, the Visarga has become Okara, but actually Vasaha is the word, and that will be Vasaha. नरके नियतं वासः भवतीत्यनुशुश्रुमा
Then Aho. Is it okay? aho vata. अहो वतत् महापापं कर्तुं व्यवसिता वयं यद्राज्य सुखलोभेन हन्तुं स्वजन मुद्यताः. Good. Amma, up to that. Amma, up to that. Rama Shankar ji. Ram Shankar Mishra ji. Ram Shankar Mishra ji. Ram Shankar Mishra ji. Okay. Usha Amma, you are the fortunate one to chant last two slokas. Last two? Okay, wait. Ram Shankar ji has come. Okay. Ram Shankar ji. Now I'm ready, Swamiji. Yes. I'm ready now. Yes, ready? Please give me a chance. Yes, of course. But I want to see your face. I want to Apratikaram Ram asastram rastrapanaya. Ram Shankar ji, please open up your video. Please open up your video. Please. Open up our video. अच्छा, just a minute. वीडियो के साइन के ऊपर एक बार क्लिक कीजिए. बस. आ गया. Wonderful. Yes. यदि माम अप्रतीकारम अशस्त्रम शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत्. Wonderful. असञ्जय उवाच एव मुक्त्वार्जुनः संख्ये रथोपस्थ उपाविश्य. रामशंकर जी, विसर्ग के पास सकार है, इसलिए विसर्ग का प्रोनाउंसिएशन सकार जैसे होगा उच्चारण. अर्जुनस संख्ये. एव मुक्त्वार्जुनः जुनस संख्ये. यस. एव मुक्त्वार्जुनः संख्ये रथोपस्थ उपाविशत् विसृज्य ससरं चापं शोकसंविग्नमानसः. बोलिए. विसृज्य, वि इज स्मॉल. विसृज्य. Yes, not विसृज्य ससरं चापं शोकसंविग्नमानसः. Then Om Tatsat. ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन Vishad Yoga. प्रथमोऽध्यायः. So can you chant Gita Dhyana few sloka? Parthaya Pratibodhitam. ओम पार्थाय प्रति No, seeing the text. नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम्. One more. नमोऽस्तु ते व्यास विशाल बुद्धे फुल्लारविन्दायत पत्र नेत्र येन त्वया भारत तैलपूर्णः प्रज्वालितो ज्ञानमय प्रदीपः प्रपन्न पारिजाताय. Ram Shankar ji, may we give little chance to Jetli ji to chant two slokas? एक मिनट. प्रपन्न पारिजाताय तोत्र वेत्रैक पाणये
ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः वसुदेव No. After that, what we chant? Sarvopanishado Gavaha. Should I? इसमें है नहीं No. इसमें है नहीं, बस Wait. Everyone Sir, start. मेरे में है नहीं सर्वोपनिषदो गावो गावः सर्वो उपनिषदो गावः दो दुग्धा गोपाल नंदन Partho वत्स Vatsas. सुतिर्भोक्ता गीतामृत दुहे नमः Ushamma. Vasudeva Sutam Devam. Please chant. वसुदेवसुतं देवो कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं मूकं करोति No. ओ सॉरी Bhishma Drona. भीष्मद्रोण तथा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवन्ते कृपेण वह्नि कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदे कैवर्तकः केशवः Bas. Soumya Amma. ओके Arasharya. पाराशर्यवचः सरोजममलम् गीतार्थगन्धोत्कटम् नानाख्यानककेसरम् हरिकथा सम्बोधना बोधितम् लोके सज्जन षट्पदैरहरहः पेपीयमानं मुदा भूयाद् भारत पंकजं कलिमल प्रध्वंसिनः श्रेयसे Amma. मूकं करोति वाचालं पंगुं Amma. Sangita. ओ सॉरी मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः सुन्वन्ति देव्यैस्तवैः I want to see your face. वेदै साङ्गपदक्रमोपनिषदेः गायन्ति यं सामगाः Sangita Amma, I want to see your face, please. Sorry, sir. Yes. Chant. यं अभी हाँ ठीक है ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति देव्यैस्तवैः स्तुन्वन्ति देव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुसुरासुरगणाः देवाय तस्मै नमः देवाय तस्मै नमः। Thank you to everyone else for your nice cooperation. I hope that you all enjoy the class and you are learning little bit by the grace of Lord Krishna. Today is the very auspicious day, Krishna Janmashtami. Wish you a very
auspicious Krishna Janmashtami. Here in the mission, there will be a small puja at 5 o'clock in the evening. So 5 to 6. Please try to participate through Zoom. 6-8 months ago, I got a video, when I saw that people are doing puja and all those things in online, and we all laughed. Then God laughed from anywhere else, I don't know. And see, we are now in that situation. So now every offering is going through online. And we are the part of the creation. So I will send the link right now, just within 5 to 10 minutes. And at 5 o'clock in the evening, please try to join. Inform your friends and others, because it is the part of our Chinmay Mission program. So you do it. Okay. Hari Om Tat Sat. Hari Om. Hari Hari Om. Hari Om. Hari Om. Hari. Hari Om. Hari Om. Hari Om.